पराशर ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, श्रीकृष्णेति बीजम्, श्रीवल्लभेति शक्तिः, शार्ङ्गीति कीलकम्, श्रीकृष्णप्रीत्यर्थे जपे विनियोगः। ॐ कृष्णः श्रीवल्लभः शार्ङ्गी विश्वक्सेनः स्वसिद्धिदः क्षीरोदधामव्यूहेशः शेषशायी जगन्मयः भक्तिगम्यः त्रयीमूर्तिर्भारार्तवसुधास्तुतः देवदेवो दया सिन्धुर्देवदेव शिखामणिः सुखभावः सुखाधारो मुकुन्दो मुदिताशयः अविक्रीयः क्रियामूर्तिरध्यात्मस्वस्वरूपवान् शिष्टाभिलक्ष्यो भूतात्मा धर्मत्राणार्थचेष्टितः अन्तर्यामी कलारूपः कालावयवसाक्षिकः वसुधायासहरणो नारदप्रेरणोन्मुखः प्रभुष्णुर्नारदोद्गी।